ॐ भूर्भुवः स्वः पुरुस्मृग्यजुः साममण्डलान्तर्गत सवितारमावाहयामीत्यावाह्य तर्पणं कुर्यात्। ॐ भूः पुरुषमृग्वेदं तर्पयामि। ॐ भुवः पुरुषं यजुर्वेदं तर्पयामि। ॐ स्वः पुरुषं सामवेदं तर्पयामि। ॐ महः पुरुषमथर्ववेदं तर्पयामि। ॐ जनः पुरुषमिति हासपुराणं तर्पयामि। ॐ तपः पुरुषं सर्वागमं तर्पयामि। ॐ सत्यं पुरुषं सर्वलोकं तर्पयामि। ॐ भूर्भुवः स्वः पुरुषं ऋग्यजुः साममण्डलान्तर्गतं तर्पयामि। ॐ भूरेकं पादं गायत्री तर्पयामि। ॐ भुवर्द्विपादं गायत्रीं तर्पयामि। ॐ स्वस्त्रिपादं गायत्रीं तर्पयामि। ॐ भूर्भुवः स्वश्चतुष्पादं गायत्रीं तर्पयामि। ॐ उषसं तर्पयामि। ॐ गायत्रीं तर्पयामि। ॐ सावित्रीं तर्पयामि। ॐ वेदमातरं तर्पयामि। ॐ सरस्वतीं तर्पयामि। ॐ पृथिवीं तर्पयामि। ॐ जयां तर्पयामि। ॐ कौशिकीं तर्पयामि। ॐ सांकृतिं तर्पयामि। ॐ सर्वापराजितां तर्पयामि। ॐ सहस्रमूर्तिं तर्पयामि। ॐ अनन्तमूर्तिं तर्पयामि। एभिर्मन्त्रैश्च यो नित्यं चतुर्विंशतिभिर्द्विजः सुतर्पयति गायत्रीं स सन्ध्याफलमाप्नुयात्।